सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। त्रयोदशं दशकं पञ्चमः श्लोकः। गदोन्मर्दे तस्मिंस्तव खलु गदायां दितिभुवो गदाघाताद्भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्तुमं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे। पदच्छेदः। गदोन्मर्दे तस्मिन् तव खलु गदायां दितिभुवः गदाघातात् भूमौ झटिति पतितायाम् अहः भोः मृदुस्मेरास्यः त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानः रुरुचिषे। अन्वयः। तस्मिन् गदोन्मर्दे तव गदायां खलु दितिभुवः गदाघातात् झटिति भूमौ पतितायां सत्याम् अहः भोः त्वं मृदुस्मेरास्यः दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानः रुरुचिषे। वराहमूर्तिः सुदर्शनचक्रं दधानः शोभते इत्याह। कदा इति पश्येम। त्वं रुरुचिषे, त्वं वराहमूर्तिः अरोचथाः शोभसे स्म इति। कदा? तस्मिन् गदोन्मर्दे, तस्मिन् पूर्वोक्ते पूर्वं वर्णिते गदोन्मर्दे गदायाः उन्मर्दे गदायुद्धे, गदायुद्धे किमभवत्? तव गदायां खलु दितिभुवः गदाघातात् झटिति भूमौ पतितायां सत्यां। तव भगवतः वराहमूर्तेः गदायां पतितायां, भगवतः हस्तस्थितायां गदायाम् अधः पतितायां सत्यां खलु। तु कथं पतिता गदा? दितिभुवः गदाघातात्, दितिभुवः दितिजस्य असुरस्य हिरण्याक्षस्य गदाघातात्, गदायाः आघातात्, गदाप्रहारात् झटिति शीघ्रं पतितायां सत्यां। भगवतः गदा यदा असुरस्य गदाघातात् भूमौ पतिता तदा इति। वस्तुतः भगवता स्वयमेव पातिता गदा। किमर्थं? मयि संरम्भयोगेनापि, संरम्भः कोपः, समाधिनैरन्तर्यं कुर्वतः मद्दासस्य सकृदपि समीहितं दासस्य अभीष्टं साधयामि इति भगवता स्वयमेव पातिता गदा इति। अहो, भगवतः भक्तवात्सल्यम् इति भावः। अहः आश्चर्यं, खेदेव। भोः त्वं, भोः अयं सम्बोधने, त्वं श्रीवराहमूर्तिः भगवान् मृदुस्मेरास्यः, मृदुस्मेरयुक्तम् आस्यं यस्य सः आस्यं वदनं मन्दस्मित विलसित वदनारविन्दः त्वं मृदुस्मेरास्यः, मृदुस्मेरवदनः त्वं। स्वस्य आयुधं शत्रुणा पातितं चेत् सामान्यजनानां कोपो वा खेदो वा भवति, परन्तु असुरस्य गदाघातात् स्वगदायां पतितायामपि भगवतः कोपो न खेदोऽपि नास्ति। अत्र भक्तवात्सल्यमेव सूचितम्। त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृतवान् इति। दनुजकुलनिर्मूलनचणं, दनुजानां कुलस्य वंशस्य निर्मूलनेन, मूलच्छेदनेन प्रसिद्धं। दनुजानाम् असुराणां दानववंशानां मूलच्छेदेन प्रसिद्धम्, असुरकुलनाशनेन प्रसिद्धं तादृशं महाचक्रं
वरायुधं सुदर्शनमिति यावत् सुदर्शनं चक्रे पूज्यमानत्वं भगवत्करसम्बन्धात् इति ज्ञातव्यम्। महाचक्रं सुदर्शनं स्मृत्वा विचिन्त्य ध्यात्वा स्मरणमात्रे एव चक्रं सम्प्राप्तं। तादृशं महाचक्रं करभुवि करतले करकमले दधानः सन् स्मरणमात्रे एव सम्प्राप्तं चक्रं वहन् धारयन् त्वं रुरुचिषे त्वं शुशुभिषे रुच दीप्तौ इत्यस्मात् लिट्लकारे आत्मनेपदे मध्यमपुरुष एकवचनं त्वं रुरुचिषे इति। जाज्वल्यमान कालचक्रतेजसा वैष्णवेन तेजसा च सञ्जात उत्कर्षं तव रूपं सकलजन चक्षुरिन्द्रियगोचरताम् अगमत् इत्याचार्याः वर्णयन्ति। धनुज कुल निर्मूलन चणम् अत्र चणप् प्रत्ययः किञ्चित् व्याकरणविषये तेन वित्तश् चुञ्चुप् चणपौ इति तृतीयान्तात् वित्ते चणप् वित्तः चात् ज्ञातः अस्मिन् अर्थे तृतीया समर्थेभ्यः शब्देभ्यः चुञ्चुप् तथा चणप् एतौ प्रत्ययौ भवतः यथा विद्यया वित्तः विद्यया ज्ञातः सः विद्या चुञ्चुः पुरुषः इति अथवा विद्याचणः पुरुषो वा। भागवते तृतीये स्कन्धे 19 अध्याये चिते भगवत्प्रयुक्ता गदा हिरण्याक्षेण स्वगदया हता सती भगवतः करात् विहता विघूर्णिता सा गता अध अपतत्। आश्चर्यं सः असुरः तदा लब्धा अवकाशः अपि अर्थात् भगवतः सकाशे अधुना आयुधं नास्ति अतः प्रहर्तुम् उत्तमः अवसरः तथापि युद्धधर्मं सम्मानयन् युद्धे प्रतियोगी निरायुधः चेत् तेन सह युद्धं न कुर्यात् इति युद्धधर्मं सम्यक् मानयन् सः असुरः निरायुधं भगवन्तं प्रकोपयन् परन्तु न प्राहरत्। स्वहस्तात् गदायां विगलितायां सत्यां सर्वतः हाहाकारे विनिर्गते सति भगवान् तस्य असुरस्य युद्धधर्मं मानयामास। भगवानपि तस्य युद्धधर्मम् आदृतवान् इति अपि च स्वीयं सुदर्शनचक्रम् अस्मरत् इत्थं भागवते वर्णितम्। तस्मिन् गदायुद्धे दितिजस्य गदाप्रहारेण भगवतः गदायां भूमौ पतितायां भगवान् मन्दस्मितवदनः असुरकुलनिर्मूलनेन प्रसिद्धं सुदर्शनाख्यं महाचक्रं स्मरणमात्रेण सम्प्राप्तं करेण वहन् शुशुभे। गदोन्मर्दे तस्मिंस्तव खलु गदायां दितिभुवो गदाघातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।